ॐ श्री पूर्णबोध गुरु तीर्थ पयोब्धि पारा कामारिमाक्ष विषमाक्ष शिरःस्पृशन्ती पूर्वोत्तरामित तरंग चरत्सु हंसा देवाली सेवित परांग्रि पयोजलग्ना जीवेश भेद गुणपूर्ति जगत्सु सत्व नीचोच्च भाव मुखनक्र गणैः समेता दुर्वाद्य जापति गिलैः गुरुराघवेन्द्र वाग्देवता सरिदमुं विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जद्वय भक्तिमद्भ्यः अघाद्रिसंभेदन दृष्टिवज्रः क्षमासुरेन्द्रो वतु मां सदायम्। श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणाल्लब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोऽयम् इष्टप्रदो मे सततम् स भूयात्। भव्यस्वरूपो भवदुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेषु दुरत्ययोपप्लवसिन्धुसेतुः। निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमुखत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः। सन्तानसम्पत्परिशुद्धभक्ति विज्ञानवाग्देहसुपाटवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा स नो व्याद्गुरुराघवेन्द्रः। यत्पादोदकसञ्चयः सुरनदीमुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घ विलसत्प्रख्यातपुण्यावहः दुस्तापत्रयनाशनो भुवि महावन्ध्यासुपुत्रप्रदो व्यङ्गस्वङ्गसमृद्धिदो ग्रहमहापापापहस्तम् श्रये। यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचः तद्दर्शनम् दुरितकाननदावभूतम्। सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वमतवर्धनः विजयीन्द्रकराब्जोऽत्थ सुधीन्द्रवरपुत्रकः। श्रीराघवेन्द्रो यतिराट् गुरुर्मे स्याद्भयापहः ज्ञानभक्तिसुपुत्रायुर्यशश्रीपुण्यवर्धनः। प्रतिवादिजयस्वान्त भेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते। अपरोक्षीकृतश्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते। दयादाक्षिण्य वैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते। अज्ञानविस्मृतिभ्रान्तिसंशयापस्मृतिक्षयाः तन्द्राकम्पवचः कौण्ठ्यमुखाये चेन्द्रियोद्भवाः। दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। ॐ श्रीराघवेन्द्राय नमः।
राघवेन्द्राय नमः। इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यम् इष्टार्थाः सिर्न संशयः। हन्तु नः कायजान् दोषान् आत्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मवित्। इति कालत्रये नित्यम् प्रार्थनाम् यः करोति सः इहामुत्राप्तसर्वेष्टो मोदतेनात्र संशयः। अगम्यमहिमालोके राघवेन्द्रो महायशाः श्रीमध्वमतदुग्धाब्धि चन्द्रोऽवत सदानगः। सर्वयात्राफलावाप्त्यै यथाशक्तिप्रदक्षिणम् करोमि तव सिद्धस्य वृन्दावनगतञ्जलम्। शिरसा धारयाम्यद्य सर्वतीर्थफलाप्तये सर्वाभीष्टार्थस्य सिद्ध्यर्थम् नमस्कारम् करोम्यहम्। तव सङ्कीर्तनम् वेदशास्त्रार्थज्ञानसिद्धये संसारे क्षयसागरे प्रकृतिदोगाधे सदा दुस्तरे सर्वावद्यजलग्रहैरनुपमैः कामादिभङ्गाकुले नानाविभ्रमदुर्भ्रमे अमितभयस्तोमादिफेनोत्कटे दुःखोत्कृष्टविषये समुद्धरगुरो माम् मग्नरूपम् सदा। राघवेन्द्रगुरुस्तोत्रम् यः पठेत् भक्तिपूर्वकम् तस्य कुष्ठादिरोगाणाम् निवृत्तिस्त्वरया भवेत्। अन्धोऽपि दिव्यदृष्टिस्य देडमूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिः स्तोत्रस्यास्य जपाद्भवेत्। यः पिबेज्जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगता दोषाः सर्वे नश्यन्ति तत्क्षणात्। यद्वृन्दावनमासाद्य पङ्गुः खञ्जोऽपि वाजनः स्तोत्रेणानेन यः कुर्यात् प्रदक्षिणनमस्कृतीः। स जङ्घालो भवेदेव गुरुराजप्रसादतः सोमसूर्यो परागे च पुष्यार्कादिसमागमे। यो नुत्तममिदम् स्तोत्रम् अष्टोत्तरशतम् जपेत् भूतप्रेतपिशाचादि पीडा तस्य न जायते। एतत्स्तोत्रम् समुच्चार्य गुरोर्वृन्दावनान्तिके दीपसंयोजनात् ज्ञानम् पुत्रलाभो भवेद्ध्रुवम्। परवादिजयो दिव्यज्ञानभक्त्यादिवर्धनम् सर्वाभीष्टप्रवृद्धिः स्यात् नात्र कार्या विचारणा। राजचोरमहाव्याघ्र सर्पनक्रादिपीडनम् न जायतेऽस्य स्तोत्रस्य प्रभावान्नात्र संशयः। यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वम् स्मरन् यः पठेत् स्तोत्रम् दिव्यमिदम् सदा न हि भवेत् तस्या सुखम् किञ्चन किन्त्विष्टार्थसमृद्धिरेव कमलानाथप्रसादोदयात्। कीर्तिर्दिग्विदिता विभूतिरतुला साक्षी हयास्योऽत्र हि। इति श्रीराघवेन्द्रार्यगुरुराजप्रसादतः कृतम् स्तोत्रमिदम् पुण्यम् श्रीमद्भिरप्पणाभिधैः। पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजताम् कल्पवृक्षाय नमताम् कामधेनवे। इति श्रीमदप्पणाचार्यकृतम् श्रीराघवेन्द्रस्तोत्रम् सम्पूर्णम्। ॐ
श्रीराघवेन्द्र गुर्वन्तर्गत भारतीरमण मुख्य प्राणान्तर्गत लक्ष्मीरमण श्रीकृष्णार्पणमस्तु हरिः ओम्।